26th श्लोकम् विरिञ्चि पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्द्री माहेन्द्री वितरिरपि सम्मीलिति दृशा महासंहारेऽस्मि विहरति सति त्वत्पतिरसौ विरिञ्चि पञ्चत्वं व्रजति हरिराप्नोति विरतिं व्रजति हरिराप्नोति विरतिं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति विनाशं कीनाशो भजति विनाशं कीनाशो भजति धनदो याति निधनम् धनदो याति निधनम् धनदो याति निधनम् वितन्त्री माहेन्द्री वितन्त्री माहेन्द्री वितन्त्री माहेन्द्री विततिरपि सम्मीलितदृशा विततिरपि सम्मीलितदृशा विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् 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 विहरति सति त्वत्पतिरसौ विहरितस्य त्वत्पतिरसौ विहरति सति त्वत्पतिरसौ विरिञ्चि पञ्चत्वं व्रजति हरिराप्नोति विरतिं विरिञ्चि पञ्चत्वं व्रजति हरिराप्नोति विरतिं विरिञ्चि पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनम् विनाशं कीनाशो भजति धनदो याति निधनम् विनाशं कीनाशो भजति धनदो याति निधनम् वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि बुद्रा विरचना गतिप्रादक्षिण्यक्रमणम् असनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिल आत्मार्पणदृश सपर्यापर्याय स्तव भवतु यन्मे विलसितम् जपो जल्पशिल्पम् जपो जल्पशिल्पम् जपो जल्पशिल्पम् सकलमपि मुद्रा विरचना सकलमपि मुद्रा विरचना सकलमपि मुद्रा विरचना गतिप्रादक्षिण्यक्रमणम् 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 असनाद्याहुतिविधिः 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 प्रणामः संवेशः प्रणामः संवेशः प्रणामः संवेशः सुखमखिल आत्मार्पणदृशा सुखमखिल आत्मार्पणदृशा सुखमखिल आत्मार्पणदृशा सपर्यापर्याय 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 स्तव भवतु यन्मे विलसितम् तव भवतु यन्मे विलसितम् तव भवतु यन्मे विलसितम् जपो जल्पशिल्पम् सकलमपि मुद्रा विरचना
जपो जल्पशिल्पं सकलमपि मुद्रा विरचना जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गति प्रादक्षिण्यक्रमणं असनाध्याहुतिविधिः गति प्रादक्षिण्यक्रमणं असनाज्याहुतिविधिः गति प्रादक्षिण्यक्रमणं असनाज्याहुतिविधिः प्रणामसंवेशः सुखमखिलमात्मार्पणदृशा प्रणामसंवेशः सुखमखिल आत्मार्पणदृशा प्रणामसंवेशः सुखमखिल आत्मार्पणदृशा सपर्यापर्याय स्तव भवतु यन्मे विलसितम् सपर्यापर्याय तव भवतु यन्मे विलसितम् सपर्यापर्याय तव भवतु यन्मे विलसितम् सुधामपि आस्वाद्य प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः करालं यक्ष्वेलं कबलितवत कालकरणा न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा सुधामपि आस्वाद्य ఒక్క నిమిషం శ్రావణి కొంచెం స్లోగా వెళ్ళమ్మా. రెండోది ఇక్కడ ఎవరో గీతలు గీస్తున్నారు, ప్లీజ్ గీయద్దు. స్టార్ట్ ది శ్లోకం అగైన్ అన్న. సుధామపి ఆస్వాద్య ప్రతిభయ జరా మృత్యు హరిణీం విపద్యంతే విశ్వే విదిశతమకాధ్యాది విశదః కరాళం యక్ష్వేలం కబలితవతః కాలకలనా న శంభోస్తన్మూలం తవ జనని తాటంక మహిమా సుధామపై ఆస్వాద్య సుధామప ఆస్వాద్య సుధామప ఆస్వాద్య ప్రతిభయ జరా మృత్యుహరిణీం ప్రతిభయ జరా మృత్యుహరిణీం ప్రతిభయ జరా మృత్యుహరిణీం విపద్యంతే విశ్వే విదిశతమఖాద్యాది విశదః విదిశతమఖమాద్య ఖాద్య దివిశదః విదిశతమఖాద్య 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 దివిషదః దివిషదః కరాళం యక్ష్వేలం కరాళం యక్ష్వేలం కరాళం యక్ష్వేలం కబలితవత కాలకలనా కబలితవతః కాలకలనా కబలితవతః కాలకలనా న శంభోస్తన్మూలం న శంభోస్తన్మూలం తవ జనని తాటంక మహిమా తవ జనని తాటంక మహిమా తవ జనని తాటంక మహిమా సుధామపి ఆస్వాద్య ప్రతిభయ జరా మృత్యుహరిణీం సుధామప ఆస్వాద్య ప్రతిభయ జరా మృత్యుహరిణీం సుధామప ఆస్వాద్య ప్రతిభయ జరా మృత్యుహరిణీం విపద్యంతే విశ్వే విధిశతమకాధ్యాది విశదః విపద్యంతే విశ్వే విధిశతమకాధ్యాది విశదః విపద్యంతే విశ్వే విధిశతమకాధ్యాది విశదః
करालं यच्छ्वेलं कबलितवतक्कालकलना करालं यच्छ्वेलं कबलितवतक्कालकलना करालं यच्छ्वेलं कबलितवतक्कालकलना नशंभोस्तन्मूलं तव जननिताटंकमहिमा नशंभोस्तन्मूलं तव जननिताटंकमहिमा नशंभोस्तन्मूलं तव जननिताटंकमहिमा किरीटं वैरिंचं परिहर पुरकैटभ परिहर पुरकैटभिवदः कठोरे कोठीरे स्कलसिजहिजंबारि मकुटं प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिः विजयते किरीटं वैरिंचं किरीटं वैरिंचं किरीटं वैरिंचं परिहर पुरकैटभविदः परिहर पुरकैटभविदः परिहर पुरकैटभविदः कठोरे कोटीरे कठोरे कोटीरे कलसि जहि जं भारि मकुटं कलसि जहि जं भारि मकुटं प्रणम्रे श्वेतेषु प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनं प्रसभमुपयातस्य भवनं प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने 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 तव परिजनोक्तिर्विजयते तव परिजनोक्तिर्विजयते किरीटं वैरिंचं परिहर पुरकैटभविदः किरीटं वैरिंचं परिहर पुरकैटभविदः किरीटं वैरिंचं परिहर पुरकैटभविदः कठोरे कोठीरे स्कलसि जहि जंबारि मकुटं रे कोटीरे स्कलसि जहि जंभारि मकुटं कठोरे कोठीरे स्कलसि जहि जंभारि मकुटं प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनं प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनं प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः गृणिभिरणिमद्याभिरभितः निषेव्ये नित्ये त्वा अहं हितः सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतो महासंवर्षाग्नि वितयधिनीराजनविधिं स्वदेहोद्भूताभिः स्वदेहो भूताभिः स्वदेहो भूता स्वदेहोद्भूताभिः स्वदेहोद्भूताभिः गृणिभिः गृणिभिः किमाद्याभिः अभ्युतः
ऋणिभि रणिमाद्याभि रभितो ऋणिभि अनिमादाभि रभितो अभितः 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 निषेव्ये नित्ये त्वाम् निषेव्ये नित्ये त्वाम् निषेव्ये नित्ये त्वाम् निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः अहमिति सदा भावयति यः अहमिति सदा भावयति यः अहमिति सदा भावयति यः किमाश्चर्यं तस्य किमाश्चर्यं तस्य किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतो त्रिनयन समृद्धिं तृणयतो त्रिनयन समृद्धिं तृणयतो महासंवर्ताग्नि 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 विरचयति नीराजन विधिं विरचयति नीराजन विधिं स्वदेहोद्भूताभिः दृणिभिः अनिमाद्याभिः अभितः स्वदेहो भूताद्भिः ఏ శ్లోకం చెప్తున్నా శ్రావణి మేడం 30 మేడం కంటిన్యూ కంటిన్యూ स्वदेहो भूताद्भिः ऋणिभि रणिमाद्याभि रभितो गृणिभिः अणिमाद्याभिः अभितः ऋणिभिः अणिमाद्याभिः रभितः निषेव्ये नित्ये त्वा अहमिति सदा अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतो సాయిలక్ష్మి గారు ఆవిడ ఆపేక మీరు మొదలు పెట్టండి తను చెప్తుండగా మీరు చెప్తే క్లాష్ వస్తుంది ఓకే ఓకే మేడం किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतो किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतो किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतो महासंवर्ताग्नि विरचयति नीराजन विधिं महासंवर्ताग्नि विरचयति नीराजन विधिं महासंवर्ताग्नि विरचयति नीराजन विधिं चन्दाय भुवनं स्थितस्तस्त सिद्धिः प्रसव परतन्त्रैः पशुपतिः पुनस्तर पुनस्त्वन्निर्बन्धाध किल पुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरधितं चतुष्षष्ट्यातन्त्रैः सकलमतिसन्धाय भुवनम् सकलमतिसन्धाय भुवनम् सकलमतिसन्धाय भुवनम् स्थितस्तत्त्वसिद्धिः
प्रसव परतंत्रैः पशुपतिः प्रसव परतंत्रैः पशुपतिः प्रसव परतंत्रैः पशुपतिः पुनस्त्वं निर्बन्धादखिल पुनस्त्वं निर्बन्धादखिल पुरुषार्धैक घटना स्वतंत्रम् पुरुषार्धैक घटना स्वतंत्रम् ते तंत्रम् क्षितितलम् अवातीतरदिदम् ते तंत्रम् क्षितितलमवातीतरदिदम् ते तंत्रम् क्षितितलमवातीतरदिदम् चतुष्षष्ट्या तंत्रैः सकलमतिसन्धाय भुवनम् चतुष्षष्ट्या तंत्रैः सकलमतिसन्धाय भुवनम् चतुष्षष्ट्या तंत्रैः सकलमतिसन्धाय भुवनम् स्थितस्तस्तस्सिद्धिः प्रसव परतंत्रैः पशुपतिः स्थितस्तत्तस्सिद्धिः प्रसव परतंत्रैः पशुपतिः स्थितस्तत्तस्सिद्धि प्रसव परतंत्रैः पशुपतिः पुनस्त्वं निर्बन्धादखिल पुरुषार्धैक घटना स्वतंत्रम् पुनस्त्वं निर्बन्धादखिल पुरुषार्धैक घटना स्वतंत्रम् पुनस्त्वं निर्बन्धादखिल पुरुषार्धैक घटना स्वतंत्रम् ते तंत्रम् क्षितितलम् अवातीतरदिदम् ते तंत्रम् क्षितितलम् अवातीतरदिदम् ते तंत्रम् क्षितितलम् अवातीतरदिदम् शिवशक्तिकामः क्षितिरधरविशीतकिरणः स्मरोऽहंसश्चक्रः तदनु च परामारहरयः अविहृल्लेखाभिः स्तिसृभिः अवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम् शिवशक्तिकामः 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 क्षितिरधरविशीतकिरणः क्षितिरधरधिरवीक्षितकिरणः क्षितिरधरविशीतकिरणः स्मरोऽहंसश्चक्र तदनु च परामारहरयः मैडम अच्छा तदनुच परामारहरयः तदनुच परामारहरयः अमीहृल्लेखाभिः तिसृभिः अवसानेषु घटिता तिसृभिः रवसानेषु घटिता तिसृभिः रवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम् शिवशक्तिकामः क्षितिरधरविशीतकिरणः शिवशक्तिकामः क्षितिरधरविशीतकिरणः शिवशक्तिकामः क्षितिरधरविशीतकिरणः शिवशक्तिः कामः क्षितिरधरविशीतकिरणाः किरणः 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 स्मरोऽहंसश्चक्र
तदनुच परामारहरयः स्मरोहंसश्चक्रस्तदनुचपरामारहरयः अमीहृल्लेखाभिः स्तिसृभिः अवसानेषु घटिता अमीहृल्लेखाभिः तिसृभिः रवसानेषु घटितौ अमीहृल्लेखाभिः तिसृभिरवसानेषु घटितौ घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम् भजन्ते वर्णास्ते तव जननि नामावयवताम् भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमाधौ तव मनो निधायेके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिकृतधाराहुतिशतैः स्मरं योनिं लक्ष्मीं త్రితయమిదమాదౌ తవ మనో మేడం కొంచెం స్లోగా చెప్పండి మేడం శ్రావణి కొంచెం స్లోగా చెప్పమ్మా దీప్తి గారు మీరు రెండు సార్లు రిపీట్ చేయండి ఆ మేడం కొంచెం స్లోగా చెప్తా రిపీట్ చేస్తా స్మరం యోనిం లక్ష్మీం త్రిదయమిదమాదౌ తవ మనో నిధాయైకే నిత్యే నిరవధి మహాభోగరసికాః భజంతి త్వాం చింతామణి గుణనిబద్ధాక్షవలయాః శివాగ్నౌ జుహ్వంతః సురభిధృతధారా హుతిశతై స్మరం యోనిం లక్ష్మీం త్రితయమిదమాదౌ తవ మనో త్రితయమిదమాదౌ తవ మనో నిధాయైకే నిత్యే నిరవధి మహాభోగరసికాః నిధాయైకే నిత్యే నిరవధి మహాభోగరసికాః భజంతి త్వాం చింతామణి గుణనిబద్ధాక్షవలయాః భజంతి త్వాం చింతామణి గుణనిబద్ధాక్షవలయాః శివాగ్నౌ జుహ్వంతః
सुरभिघृतदाराहुतिशतै शिवाग्नौ जुह्वन्तः सुरभिघृतदाराहुतिशतै शिवाग्नौ जुह्वन्तः सुरभिघृतदाराहुतिशतै शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनखम् अतस्तेषश्चेष्टिजय उभयसाधारणतया हितस्तम्भङ्गो वां समरसपरानन्दपरयोः शरीरं त्वं शम्भोः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगं शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् भगवति नवात्मानमनघम् अतःशेषशेषि उभयसाधारणतया य उभयसाधारणतया स्थितस्सम्बन्धोवां समरसपरानन्दपरयोः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगम् शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगम् शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् तवात्मानं मन्ये भगवति नावात्मानमनघम् तवात्मानं मन्ये भगवति नावात्मानमनघम् अतःशेषश्चेष्टिजय उभयसाधारणतया अतःशेषश्चेष्टिजय उभयसाधारणतया स्थितस्सम्बन्धोवां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्तारधिरसि त्वमापः त्वं भूमिं त्वयि परिणतानां न हि परं त्वमेव स्वात्मानं परिण्मयितुं विश्ववपुष चिदानन्दाकारं शिवयुवतिभावेन बिभृषे मनस्त्वं व्योमत्वं मरुदसि मरुत्सारधिरसि त्वमापः त्वं भूमिं त्वयि परिणतायां नहि परं त्वमेव स्वात्मानं
परिणमयितुं विश्ववपुष परिणमयितुं विश्ववपुष परिणमयितुं विश्ववपुष चिदानन्दाकारं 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 शिवयुवति भावेन बिभृषे शिवयुवति भावेन बिभृषे शिवयुवति भावेन बिभृषे मनस्त्वं व्योमत्वं मरुदसि मरुत्सारधिरसि मनस्त्वं व्योमत्वं मरुदसि मरुत्सारधिरसि मनस्त्वं व्योमत्वं मरुदसि मरुत्सारधिरसि त्वमापः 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 त्वं भूमिस्त्वयि परिणतायां नहि परम् त्वं भूमिस्त्वयि पराणां नहि परम् स्वयि स्वयि त्वं भूमिस्त्वयि पराणां स्वरि स्वयि परिणतायां नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुष त्वमेव स्वात्मानं परिणमयितुं विश्ववपुष त्वमेव स्वात्मानं परिणमयितुं विश्ववपुष चिदानन्दाकारं शिवयुवति भावेन बिभृषे चिदानन्दाकारं शिवयुवति भावेन बिभृषे चिदानन्दाकारं शिवयुवति भावेन बिभृषे Ani, we will do from 26 Ninchimma. Yes, ma'am. Kuncha sloga chadu. Okay, ma'am. Okay, start. Virinchi panchatvam vrajati hari rapnoti viratim vinasham ke nasho bhajati dhanadoyati nidhanam nitandri mahendri vitatirapi sammilita drisha महासंहारेस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिप्रादक्षिण्यक्रमणम् असनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृश सपर्यापर्याय तव भवतु यन्मे विलसितम् सुधामपि आस्वाद्य प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे विदिशतमकाध्यादिविशदः करालं यक्ष्वेलं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरकैटभविदः कठोरे कोठीरे स्कलसि जहि जम्भारि मकुटं प्रणम्रे स्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहो भूताभिः गृणिभिः अनिमाद्याभिः अभितः निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः हिमाश्चर्यं तस्य त्रिनयन समृद्धिं त्रिनयतो महासंवर्ताग्नि विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितस्तस्तस्सिद्धिः प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धाधखिल पुरुषार्धैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलम् अवातीतरदितम् शिवशक्तिः कामः
क्षितिरधर विशीत किरणः स्मरोहं सस्यक्रः तदनु च परामारहरयः अमीहृल्लेखाभिः स्तिश्रुभिः अवसानेषु घटित भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषी त्यय उभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारधिरसि त्वमापः त्वं भूमि त्वयि परिणतायां न हि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुष चिदानन्दाकारं शिवयुवति भावेन बिभृषे